ॐ सर्वश्रुतिशिरोरत्न समुद्भासितमूर्तये वेदान्ताम्बुजसूर्याय तस्मै श्रीगुरवे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। उद्भवस्थितिसंहारकारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं रामवल्लभाम्। उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। रामकृष्णमहं वन्दे पूर्णं ब्रह्म सनातनं सच्चिदानन्दरूपोऽपि योऽवतीर्णो युगे युगे। मातरं शारदां वन्दे जगन्मात्रे स्वरूपिणीं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। शिवानन्दमहं वन्दे तारकेश्वररूपिणं लीलासहचरं नित्यं महापुरुषसंहितम्। अध्यात्म रामायणस्य अयोध्याकाण्डस्य अष्टमाध्यायान्तर्गतं विषयमाश्रित्य अस्माकम् आलोचनं प्रचलद् अस्ति। तत्र भरतः समागतः चण्डालराजस्य राममित्रस्य गुहस्य स्थानं शृङ्गवेरपुरम् आसीत्। तस्य स्थानं तत्स्थानं समागतवान् भरतः शत्रुघ्नेन सह तथा अयोध्यावासिभिः सह वसिष्ठादिभिः सह मातृभिः सह सर्वैः सह समागतः तत्र शृङ्गवेरपुरं। यतः स अवगतवान् पूर्वमेव यत् श्रीरामचन्द्रः वनवासकाले अयोध्यातः वनवासार्थं यदा प्रस्थितः तदा आदौ प्रथममेव शृङ्गवेरपुरं समागतवान्। तत्र आगत्य शिबिरं संस्थाप्य निशामेकां यापितवान्। सर्वैः सह निशामेकां तत्र गङ्गायास्तटे यापितवान्। एतत् श्रुत्वा स भरतः तत्रागत्य गुहं प्रति निवेदितवान् यत् कुत्र रामचन्द्रः
ससेनः सलक्ष्मणः कुत्र निवासं कृतवान् इति। स तु दिदृक्षुरासीत्। स भरतः दिदृक्षुरासीत्। रामचन्द्रः कुत्र निवासं कृतवान्? तत्र गङ्गायास्तटे तस्य शृङ्गवरपुरे निवासकाले अवस्थानकाले। एतत्तु श्रीरामं प्रति भरतस्य या अविचलिता भक्तिः, गम्भीरा भक्तिः, तस्या भक्तेः एव निदर्शनम्। यतः स आगत्य तत्र शृङ्गवरपुरम् आगत्य पृष्टवान् कुत्र निशायापनं कृतवान् रामचन्द्रः सीतया लक्ष्मणेन च सह। अत्र अस्ति सीताभरण संलग्न स्वर्णबिन्दुभिरञ्चितं दुःख संतप्त हृदयो भरतः पर्यदेवयत्। भरतः तस्य लक्ष्मणस्य अथवा सलक्ष्मणस्य ससीतस्य रामचन्द्रस्य शय्यां दृष्ट्वा परिदेवनं कृतवान्, विलापं कृतवान्। दुःख संतप्त हृदयो, दुःख संतप्त हृदयस्य विलापं कृतवान्। अत्र कारणं किम्? यतः वनवासकाले तु एवमेव भविष्यति। स स्वयं कथयति तस्य परिदेवनं प्रति कारणम्। अहो अति सुकुमारी या सीता जनकनन्दिनी प्रासादे रत्नपर्यङ्के कोमलास्तरणे शुभे रामेण सहिता शेते सकथं कुशविष्टरे। एतदेव तस्य दुःखं प्रति कारणम्। अत्र यदुक्तं मूले अध्यात्म रामायणे दुःख संतप्त हृदयः आसीत् स भरतः। अत्र दुःखं प्रति कारणं स स्वयमेव प्रकटितवान्। स भरतः यत् अहो अतिसुकुमारी या सीता जनकनन्दिनी, जनकनन्दिनी या सीता प्रासादे रत्नपर्यङ्के कोमलास्तरणे शयनं कुर्वती आसीत्। सा कथम् एतादृशे कुशास्तीर्णे स्थाने शयनं कृतवती? प्रासादे रत्नपर्यङ्के कोमलास्तरणे शुभे रामेण सहिता शेते सा कथं कुशविष्टरे। कुश समावृते स्थाने सा शयनं कृतवती। तदनन्तरं तु भरतः एतत् यद् दुःखं तैरनुभूतं तत्प्रति स एव कारणम् इति उक्तवान्। सीता रामेण सहिता दुःखेन मम दोषतः। रामेण दुःखेन सह सीता तत्र सहिता। दुःखेन, यतः अत्र तु परिमण्डलं न अनुकूलमासीत्। प्रासादे यत् समुपलभ्यते तत्तु अत्र नास्ति किमपि। दुःखमेव सर्वत्रैव। गमने दुःखम्, उपवेशने दुःखं, शयने दुःखम्, आहारे दुःखं, सर्वमेव दुःखमयम्। अत्र भरतः कथयति मम दोषतः एतेषां यद् दुःखं तत्प्रति अहमेव कारणम्। धिङ्वां जातोऽस्मि कैकेय्यां पापराशि समानतः मन्निमित्तम् इदं क्लेशं रामस्य परमात्मनः। यतः मम माता मम जननी कैकेयी इच्छति स्म यत् अहमेव अयोध्यायाः नरपतिर्भविष्यामि इति। यतः तस्या मनसि एतादृशी इच्छा संजाता। दशरथो अपि प्रतिज्ञाबद्धः आसीत्। अतएव प्रतिज्ञानुसारं दशरथः कैकेय्या एतत् निवेदनं स्वीकृतवान्।
तत्स्वीकृत्य तो रामचंद्र यथा दशरथस्य मम जनकस्य सत्यरक्षा भवेत् सत्यपालनं भवेत् अतएव अयोध्यां तत्क्षणमेव त्यक्त्वा वनं समागतवान्। अतः कथयति मम दोषतः तदनन्तरं स कथयति मां धिक् धिक्कारवचनम् आत्मानं प्रति उच्चारयति स भरतः। यतः कारणं किं स कथयति यतः कैकेय्यां पापराशि समानतः मम जन्म अभूत् जातोऽस्मि कैकेय्यामहं जातः कैकेयी गर्भे अहं जातः काचित् सा कैकेयी स कथयति पापराशि समानतः। पापराशि समानतो इत्युक्ते पापराशि समाने अथवा समानायां कैकेय्याम् अहं जातोऽस्मि। संस्कृते तु तस् इति कश्चन प्रत्ययः अस्ति स तु सार्वविभक्तिकः। सर्वासां विभक्तीनाम् अर्थं द्योतयितुं तस्य प्रत्ययस्य प्रयोगो भवति। यथा अत्र सप्तमी विभक्तिं सूचयितुम् अत्र समानतः इत्यत्र तस् प्रत्ययस्य प्रयोगः। कैकेय्यां पापराशि समानायां कुतः पापराशि समानायां यतः सा याचितवती रामचन्द्रस्य परमात्मनः वनवासं याचितवती। एतदेव तस्य पापराशि तुल्यतां प्रति कारणं। मन्निमित्तम् इदं क्लेशं रामस्य परमात्मनः। इदं क्लेशं मन्निमित्तं रामस्य परमात्मनः। रामस्य परमात्मनः रामस्य इदं क्लेशं मन्निमित्तम्। एतत् पूर्वमपि अस्माभिः आलोचितं यत् अध्यात्मरामायणे तथा केषुचित् प्राचीनेषु ग्रन्थेषु अपाणिनीयः प्रयोगोऽपि दृश्यते। सामान्यतः क्लेशशब्दस्य सर्वत्र पुंसि एव प्रयोगो भवति, परन्तु अत्र नपुंसके तस्य प्रयोगः। मन्निमित्तं क्लेशं क्लेशशब्दस्य तु पुंसि एव प्रयोगो भवति। पञ्चक्लेशाः यथा योगदर्शने अस्ति अविद्या अस्मिता रागद्वेष अभिनिवेशश्च क्लेशशब्दस्य पुंसि, परन्तु अत्र नपुंसक एव। इदं क्लेशं मन्निमित्तमेव। मन्निमित्तं कुतः यतः सा कैकेयी वाञ्छति स्म यत् ममैव राज्यलाभो भवतु राजसिंहासनारोहणं भवतु। अतएव अहमेव रामचन्द्रस्य दुःखं प्रति कारणं वनगमनं प्रति कारणम्। अहोहोति सफलं जन्म लक्ष्मणस्य महात्मनः राममेव सदान्वेति वनस्थम् अपि हृष्टधीः। पुनरपि कथयति स यत् अहो अतिसफलं जन्म लक्ष्मणस्य महात्मनः। स तु कथयति भरतः लक्ष्मणः महात्मा इति। किमर्थं यतः रामस्य अनुगमनं स कृतवान्। रामः साक्षात् परमेश्वरः। अतएव परमेश्वरस्य सपर्यार्थं सेवार्थं परिचर्यार्थं तस्य अनुगमनं स कृतवान्। स्वयमेव प्रासादशुकं सर्वथा परित्यज्य। एतेन तस्य महाभाग्योदयः अभूत् इति कथयति स भरतः। अतिसफलं जन्म लक्ष्मणस्य महात्मनः। जन्मनः साफल्यम् अत्रैव भगवत्परिचर्यायाम्। अत्र तु न केवलं परिचर्यायां भगवत् सन्निधिरेव अभूत् तस्य। भगवत् सान्निध्यं रामचन्द्र साक्षात् परमात्मा तस्य परमात्मनः रामचन्द्रस्य सन्निधौ एव आसीत् स लक्ष्मणः 14 वर्षाणि यावत्। अतएव महाभाग्योदयः अभूत् तस्य लक्ष्मणस्य। स लक्ष्मणस्य महात्मा सफलं जन्म तस्य जन्म सफलं। यदि परमात्मा सन्निधौ अवस्थानं भवति कस्यचित् तदानीं तु
तस्य जन्म सफलमेव यतो परमात्मा साक्षात्कारेण तस्य परिचर्यया जीवितस्य यल्लक्ष्यम् अभीष्टलाभः तत्त्व साक्षात्कारः तत्तु भवत्येव। अतः कथयति सफलं जन्म लक्ष्मणस्य महात्मनः राममेव सदान्वेति वनस्थमपि हृष्टधीः न केवलं सन्निधौ अवस्थानम्। अत्र भरतः कथयति हृष्टधीः तस्य धीः हृष्टा आसीत् आनन्दिता आसीत् सर्वदैव स उत्फुल्लः आसीत्। स लक्ष्मणः सर्वं क्लेशम् अभिगणय्य सहित्वा रामेण सह स वनवासं कृतवान्। तस्य मनसि तु कोऽपि खेदः नासीत् दुःखानुभवो नासीत्। अतः कथयति हृष्टधीः वनस्थमपि रामं सदा अन्वेति। रामः यदा अयोध्यायां प्रासादे आसीत् तदानीं तस्य परिचर्या तस्य अनुगमनं तस्य सह स्थितिः सम्भवति एव अनायासेन एव सर्वं भवितुमर्हति। परन्तु यदा वनस्थ एव रामः तदानीमपि तस्य अनुगमनं तस्य परिचर्यादिकं तु न अनायासेन भवितुमर्हति क्लेशकरं तद्भवति। अतः कथयति वनस्थमपि राममेव सदा अन्वेति स हृष्टधीः। तस्य रामचन्द्रस्य परिचर्यायां वनवासकाले दुःखानुभवे तस्य मनसि न कश्चन खेदः न किमपि दुःखम् अनुभूतम्। अतः स हृष्टधीः आसीत् स लक्ष्मणः। अहं रामस्य दासाये तेषां दासस्य किङ्करः यदि स्यां सफलं जन्म मम भूयान्न संशयः। तस्य तु विनयः लक्ष्मणस्य विनयः एतत्तु अपेक्षितम् एव। ये अध्यात्मराज्ये उन्नतिं वाञ्छन्ति ते तु अवश्यमेव विनयिनः स्युः। अत्र कथयति राम अहं तु भरतः कथयति अहं तु रामस्य दासा ये तेषां दासस्य किङ्कर यदि स्याम्। यदि अहं रामस्य ये दासाः यतः रामचन्द्रः साक्षात् परमेश्वरः तस्य सन्ति नैके दासाः भृत्याः किङ्कराः परिचारकाः तेषां यः दासः अस्ति तेषां रामभृत्यानां रामकिङ्कराणां ये यः दासः अस्ति तस्य दासस्य किङ्करः भृत्य अहं यदि स्यां। स कथयति भरतः यदि स्यां भवेयं तदा मम जन्म सफलं भूयात् अत्र नास्ति संशयः न संशयः कथयति। भ्रातर्जानासि यदि तत् कथयस्व ममाखिलं यत्र तिष्ठन्ति तत्राहं गच्छाम्यानेतु मञ्जसा। गुहकं सम्बुध्य स कथयति भ्रातः नाम गुहक यदि जानासि तत् कथयस्व। यदि जानासि कुत्र इदानीं निवसति रामचन्द्रः तत् कथयस्व मम अखिलं कथयस्व सर्वं वृत्तान्तं कृपया कथय इति गुहसविदे प्रार्थयते स भरतः। यत्र तिष्ठन्ति तत्राहं गच्छामि आनेतुम् अंजसा। यत्र स रामचन्द्रः सभार्यः स लक्ष्मणः तिष्ठति तत्र अंजसा आनेतुं गच्छामि। अंजसा नाम अचिरमेव शीघ्रमेव। एतत्तु अव्ययपदम्। संस्कृतव्याकरणे तु सन्ति बहूनि अव्ययपदानि। अंजसा इति एकम् अव्ययपदम्। अहम् अंजसा गच्छामि तमानेतुम्। गुहस्तं शुद्धहृदयं ज्ञात्वा सस्नेहमब्रवीत् देव त्वमेव धन्योऽसि यस्य ते भक्तिरीदृशी। रामे राजीवपत्राक्षे सीतायां लक्ष्मणे तथा
चित्रकूटाद्रि निकटे मंद्याकिन्यः विदूरतः मुनीनामाश्रमपदे रामस्तिष्ठति सानुजः। इदानीं तु संकेत प्रदानं कुत्र निवसति स रामचन्द्रः तत्तु स्पष्टं स उक्तवान्। चित्रकूटे कथ्यते यत् 14 वर्ष वनवास काले प्रायेण सार्धैकादश वर्षाणि स तत्रैव चित्रकूट पर्वते निनाय रामचन्द्रः इति कथ्यते। गुहमुखात् स ज्ञातवान् कुत्र इदानीं निवसति स रामचन्द्रः। परन्तु गुह भरतस्य रामं प्रति अनुरागं भक्तिं दृष्ट्वा अतीव चकितः विस्मितः सञ्जातः। स कथयति गुहस्तं शुद्ध हृदयं ज्ञात्वा सस्नेहम् अब्रवीत्। मन्ये तु अस्माभिः स्मर्यते भवद्भिः स्मर्यते यत् यदा स भरतः ससैन्यः तत्र समागतः शृङ्गबेरपुरं तदानीं गुहस्य मनसि तु कश्चन संशयः जातः। किमर्थं भरतः यस्तु राजपदारूढः भविष्यति स कथं राज्यं परित्यज्य सेनाभिः सार्धम् अत्र समागतवान्। मन्ये तु किमपि गूढं कारणमस्ति, रामचन्द्रस्य अनिष्टसाधनं भवितुमर्हति। अतएव स किञ्चित् शङ्कितः आसीत्। एतत्तु पूर्वमेव अस्मिन् अध्यात्मरामायणग्रन्थे संसूचितम्। परन्तु इदानीं रामचन्द्रं प्रति तस्य भरतस्य एतादृशो अनुरागः, एतादृशी भक्तिः विद्यते इति दृष्ट्वा तु तस्य सर्वे संशयाः सर्वा शङ्काः अपगताः। अस्मादेव हेतोः अत्र कथयति गुहस्तं शुद्ध हृदयं ततु अवगतवान् यत् भरतस्य मनसि अन्यत् किमपि नास्ति, गूढा अभिसन्धि कापि न विद्यते। अतएव स तु स्पष्टं विज्ञातवान् स गुह यत् अयं शुद्ध हृदयः। शुद्ध केवलं तस्य मनसि रामं प्रति अव्यभिचारिणी भक्तिरस्ति। अतएव तस्य हृदयं तस्य मनः शुद्धमेव। शुद्ध हृदयं ज्ञात्वा सस्नेहम् अब्रवीत्। स्नेहेन सह सस्नेहम् अब्रवीत् स गुह देव त्वमेव धन्योऽसि। स तु कथयति यत् अनन्तरम् अस्माभिः ज्ञायते यत् भरद्वाजोऽपि भरतमुद्दिश्य एतदुक्तवान् यत् लक्ष्मणादपि तव भक्तिः रामचन्द्रे बहुगुण समन्विता। न केवलं लक्ष्मणस्य रामं प्रति भक्तिरस्ति, तब रामचन्द्रं प्रति या भक्तिः सा तु लक्ष्मणापेक्षया बहुगुणान्विता। अत्र कथयति स गुह धन्योऽसि यस्य ते भक्तिरीदृशी। भक्तिर्नाम परमानुरागः, परम प्रेम रूपा एव भक्ति। अत्र तु एतत् स्फुटमेव। मातुलालयात् समागत्य यदा सर्वं स ज्ञातवान् तथा कुलपुरोहितः वसिष्ठो यदा तम् आदिष्टवान् यत् त्वं राजा भव, राजसिंहासनारोहणं कुरु, तदानीं तु स सर्वं प्रत्याख्यातवान्। परद्युरेव स अयोध्यातः निर्गतः। केवलं तस्य मनसि रामचिन्ता। एतेन किं सूचितं तस्य मनः रामचन्द्रे एव लिप्तं संलग्नं निहितमासीत्। अतः
भक्तिर ईदृशी भक्ति स गुह अपि कथयति यत् भक्तिर ईदृशी तव अस्ति रामचन्द्रे कीदृशोऽयं रामचन्द्रः पुनरपि वर्णयति स गुह रामे राजीवपत्राक्षे सीतायां लक्ष्मणे तथा गुह कथयति न केवलं रामचन्द्रं प्रति तव अव्यभिचारिणी भक्तिः परन्तु सीतायां लक्ष्मणे च सीतायां लक्ष्मणे च यतः पूर्वमेव अस्माभिरालोचितं शृङ्गवेरपुरम् आगत्य स तु दिदृक्षुर् अभूत् कुत्र रामचन्द्रः सीतया सह शयनं कृतवान् यदा स अवगतवान् यत् कुशास्त्रिते स्थाने एव अतिकठिने कण्टकमये स्थाने एव रात्रियापनं कृतवान् तदानीं स अतीव दुःखितः सञ्जातः एतेन रामं प्रति सीतां प्रति च तस्य तथा लक्ष्मणं प्रति च तस्य अनुरागः तस्य भक्तिः प्रकटितः अस्मादेव कारणात् स कथयति गुह रामे राजीवपत्राक्षे सीतायां लक्ष्मणे तथा भक्तिर् ईदृशी रामविषये तु राजीवपत्राक्ष राजीवं नाम पद्मं कमलं तस्य पत्रं नाम दलं दलवत् अक्षिणी अक्षिद्वयं यस्य स एव राजीवपत्राक्षे दीर्घ लोचन विशिष्टे रामे तथा सीतायां लक्ष्मणे च चित्रकूटाद्रिनिकटे मन्दाकिन्याः विदूरतः मुनीनामाश्रमपदे रामस्तिष्ठति सानुजः तो अस्माभिः पूर्वम् आलोचितं यत् शृङ्गवरपुरं परित्यज्य गङ्गां तीर्त्वा स उपस्थितः अभूत् रामचन्द्र सीतया तथा लक्ष्मणेन सह भरद्वाजमुनेराश्रमम् भरद्वाजमुनेराश्रमं तु प्रयागराजस्थाने विराजते इदानीमपि कथ्यते स आश्रमः विद्यमानः अस्ति स तु भरद्वाज आसीत् महामुनिः आसीत् स भरद्वाजः वेदेषु आयुर्वेदेषु तथा पुराणादिषु तथा समरविज्ञानेषु तस्य प्रावीण्यम् आसीत् तत्प्रतिष्ठितं गुरुकुलम् अति प्रसिद्धम् आसीत् स आसीत् तस्य गुरुकुलस्य प्राचार्यः तत्र नैके विद्यार्थिनः नानादिग्देशेभ्यः समागता भवन्ति स्म आदौ रामचन्द्रः भरद्वाजमुनिसकाशं गतवान् तदनन्तरं भरद्वाजेन निर्देशितः सन् स चित्रकूटपर्वतं गतवान् एतदेव वर्णनं प्राप्यते स कथयति गुह चित्रकूटाद्रिनिकटे मन्दाकिन्याः विदूरतः तत्र चित्रकूटे प्रवहति मन्दाकिनी नदी तत्र रामचन्द्रः यत्पूर्वम् अस्माभिरालोचितं सार्धैकादशवर्षाणि यापितवान् तत्र गोस्वामी तुलसीदासः अपि तस्मिन् चित्रकूटे पर्वते बहुकालं यावत् बहुवर्षाणि यावत् निवासं कृतवान् तत्र रामघट्टमिति प्रसिद्धं स्थानमेकमस्ति चित्रकूटाद्रिनिकटे चित्रकूटाद्रिपर्वतस्य निकटे मन्दाकिन्याः विदूरतः मुनीनाम् आश्रमपदे रामस्तिष्ठति सानुजः तत्र मुनीनाम् आश्रमे रामस्तिष्ठति सानुजः अनुजेन लक्ष्मणेन सह जानक्या सहितो नन्दात् सुखमस्ते किल प्रभु तत्र गच्छामहे शीघ्रं गंगां तर्तुम् इहार्हसि जानक्या सहितो नन्दात् सुखमस्ते किल प्रभु आनन्दात् आनंद हेतोः सुखम अनायासेन क्लेशं विना आस्ते निवसति
तत्र प्रभु तत्र गच्छामहे शीघ्रम्। अत्रापि अपाणिनीय प्रयोगः गम धातु सर्वदैव परस्मैपदी भवति। अत्र तु आत्मनेपदे प्रयोगः। तत्र गच्छामहे शीघ्रं गंगां तर्तुम् इहार्हसि। गुहमुद्दिश्य भरत कथयति त्वम् अर्हसि गंगां तर्तुम्। गंगा पारं यथा भवेत् गंगा तरणं यथा भवेत् तदर्थं प्रबन्धः कृपया त्वया विधातव्यः। इत्युक्त्वा त्वरितं गत्वा नावः पञ्चशतानि च समानयत् ससंन्यस्य तर्तुं गंगां महानदीम्। एतादृशं वचनम् उक्त्वा इत्युक्त्वा यत् शीघ्रं गंगां तर्तुम् इहार्हसि हे भरत एवं गुह उक्तवान्। इत्युक्त्वा त्वरितं गत्वा, त्वरितं नाम शीघ्रमेव अविलम्बेन नावः पञ्चशतानि समानयत्। स गुहराज गुहराज अतएव तस्य नौयानानि आसन् बहुशः। अतएव पञ्चशतानि अत्र उक्तं। यतः अयोध्यापुरतः नैके जनाः तत्र समागताः भरतेन सह, तथा राजमातरः समागतवत्यः। राजपुरोहितः कुलपुरोहितः वसिष्ठः अपि समागतः। अतएव नैके मनुष्याः तत्र आसन्। अतएव पञ्चशतानि नावः पञ्चशतानि स समानयत्। ससंन्यस्य तस्य भरतस्य तर्तुं गंगां महानदीम्। गंगां महानदीम्। अत्र गंगा विषये तु विशेषणमेकं प्रदत्तं। यद्यपि महानदी इति काचन नदी अस्ति छत्तीसगढ़ प्रदेशे, मन्ये तु तत्रैव तस्या महानद्याः उत्पत्तिः। तदनन्तरं तु ओडिशा प्रदेशम् अतिक्रम्य तस्य गमनं भवति। अतिक्रम्य तस्य बङ्गोपसागरे तस्या विलयो भवति इति कथ्यते। परन्तु सा महानदी तु अत्र न, परन्तु गङ्गायाः विशेषणमिदं महानदी। यतः गङ्गा विष्णुपादसम्भूता त्रिपथगामिनी गंगा। गंगा पावनी, पावनी शक्ति ही गंगाया तु अतुलनीया एव। तत्पुराणेषु प्रसिद्धमेव यत् सगरराजस्य 60,000 पापविलयः पापविमुक्तिः गंगाजलस्पर्शेण अभूत्। गंगासागर विषयाख्यानं सर्वे जानन्ति। अतः कथयति अत्र गंगां महानदीम्। गंगा तो स्वर्गे अपि प्रवहति मंदाकिनी इति, तथा अत्र मर्त्ये भागीरथी इति, पाताले भोगवती इति, तथा हिमालय महादेव जटा समुद्भूता एव गंगा इत्यपि कथ्यते। यद्यपि गोमुखस्थानतः हिमालये गोमुखस्थानतः गंगायाः उत्पत्तिरिति कथ्यते, परन्तु एवं पौराणिकमाख्यानमस्ति यत् स्वर्गतः यदा मन्दाकिनी धारायाः पतनम् अभवत् तदानीं तु तस्याः वेगं धारयितुं महादेवः एव केवलं समर्थः आसीत्। अतः महादेवजटातः तस्या गङ्गायाः प्रवाहः भूतले भागीरथी रूपेण प्रचलितः आसीत्। अतः गंगा महानदी इति विष्णुपाद संभूता गंगा। तर्तुं गंगां महानदीं स्वयमेव आनिनाय एकं राजनाभं गुहस्तदा। भृत्यद्वारेण तस्य सैन्यद्वारेण स गवां 500 आनीतवान् स गुह। परन्तु एकं महाराजनाभं स आनिनाय स्वयं। एकां राजनाभं, यतः भरतस्य कृते भरतस्तु
रामस्य भक्तः अतिमहान् भक्तः अतएव तस्य कृते तु तथा शत्रुघ्नस्य कृते तथा राजमातॄणां कृते पृथक्तया एव नौयानस्य प्रबन्धनं विधातव्यम् इति निश्चित्य राजनावं गुहस्तदा आनिनाय एकाम् आरोप्य भरतं तत्र शत्रुघ्नं राममातरं वसिष्ठं च तथान्यत्र कैकेयीं चान्ययोषितः अन्यत्र तु एतेषाम् एव आरोपणम् अभूत् वसिष्ठं च तथान्यत्र कैकेयीं चान्ययोषितः कैकेयी तथा अन्ययोषितः अन्ये ये पुरजोषितः तत्र आगतवत्यः तेषां सर्वेषाम् आरोपणं तु अपरस्मिन् नौयाने अभूत् तीर्त्वा गंगां ययौ शीघ्रं भरद्वाजाश्रमं प्रति दूरे स्थाप्य महासैन्यं भरतस्सानुजो ययौ यत्पूर्वमेव अस्माभिः दृष्टम् आलोचितं यत् भरद्वाजाश्रमं आदौ रामचन्द्रः गतवान् चित्रकूट गमनात् पूर्वं यद्यपि रामचन्द्र भरद्वाजेन एवं अनुरुद्धं यत् अत्रैव तस्य स्थितिर्भवतु इति प्रयागराजे भरद्वाजाश्रमे परन्तु एतन्न रामचन्द्रः स्वीकृतवान् यतः एतत् स्थानं भरद्वाज आश्रमस्थानं तु अयोध्यातः न अतिदूरे वर्तते अतएव प्रायः अयोध्यानिवासिनः अत्र समागच्छन्ति अतएव रामचन्द्रः तस्मात् प्रयागराजतः अन्यत्र एव चित्रकूट पर्वतम् एव गन्तुं मनश्चक्रे तीर्त्वा गंगां वसिष्ठं च तथा तीर्त्वा गंगां ययौ शीघ्रं भरद्वाजाश्रमं प्रति दूरे स्थाप्य महासैन्यं भरतस्सानुजो ययौ भरतस्सानुजः नाम शत्रुघ्नेन सह तत्र ययौ महासैन्यं दूरे संस्थाप्य यतः आश्रमसविधे सैन्यानां तु गमनं न समीचीनं शान्तमेव आश्रमपदम् अतएव तत्र सैन्यानां बहुजनानां जनसङ्घस्य तु तत्र गमनं न समीचीनम् अतएव बहुदूरे संस्थाप्य महासैन्यं भरतः सानुजो जजौ आश्रमे मुनिमासीनं ज्वलन्तमिव पावकं दृष्ट्वा ननाम भरतः साष्टाङ्गम् अतिभक्तितः तत्र भरद्वाजाश्रमं गत्वा स कीदृशं मुनिं दृष्टवान् आसीनम् उपविष्टं ध्यानासीनं पुनरपि कीदृशं ज्वलन्तमिव पावकं यदा पावकः जलति तदानीं तु धूमस्पर्शः प्रायः न दृश्यते एवमेव अत्र उच्यते तस्य भरद्वाजस्य वर्णनवेलायां स आसीत् ज्वलन्तमिव पावकं ज्वलन्तमिव पावकं तं मुनिं भरद्वाजम् आसीनं स दृष्टवान् एतेन किं सूचितं यत् तस्य भरद्वाजस्य मायास्पर्शो न भवति यद्यपि स देहधारी परन्तु अयं न मायाधीनः कर्मवशादेव अस्माकं जन्म भवति कर्म तु अविद्यावशादेव भवति आत्मस्वरूपं येन जानन्ति तेव कर्मणि एव निरता भवन्ति अहं कर्ता अहं भोक्ता इति चिन्तयन् परन्तु अयं महर्षिः यत्पूर्वमेव उक्तं स तु सर्वविद्याप्रवीणः आसीत् अत्र उच्यते स आसीत् ज्वलन्तमिव पावकं ज्वलन्तः पावक इव आसीत् पावके तु औज्ज्वल्यमेव विद्यते
तत्र तु धूमस्पर्श प्रायः नास्ति, तो यतः ज्वलन्तमिव इत्युक्तम् एतेन एतदेव सूचितं यत् निर्धूमः वह्निरिव स आसीत्। अत्र निर्धूमः वह्निरिव इत्यनेन किं सूचितम्? एतदेव सूचितं यत् तत्र मायास्पर्श अविद्यास्पर्श कथमपि नासीत्। अविद्यायाः मायायाः वा अपरं नाम तम इति। अतएव तमः संस्पर्शः तस्य नासीत्। एतदेव संसूचयितुमत्र उक्तं ज्वलन्तमिव पावकम्। तं दृष्ट्वा ननाम भरतः। आदौ तु प्रणाम निवेदनम्। इयमेव अस्माकं परंपरा, भारतवर्षीया परंपरा, यत् मुनिं दृष्ट्वा श्रद्धार्हं जनं दृष्ट्वा आदौ प्रणाम निवेदनं विधातव्यम्। एतदेव स कृतवान् भरतः। दृष्ट्वा ननाम भरतः साष्टांगम् अतिभक्तितः। साष्टांग प्रणाम एतत् पूर्वमेव अस्माभिः असकृदालोचितं यत् पूर्णतया एव समर्पणम्। एतदेव साष्टांग प्रणिपातस्य तात्पर्यम्। पूर्णतया समर्पणम्। भरद्वाज सविधे, यतः भरद्वाज महाज्ञानी, स तु साक्षात् ब्रह्मज्ञः, ब्रह्मनिष्ठ पुरुषः, ब्रह्मिष्ठ पुरुषः। अतएव तत्सकाशं स आत्मसमर्पणं कृतवान् साष्टांग प्रणिपात निवेदन द्वारा। ननाम भरतः साष्टांगम् अतिभक्तितः। ज्ञात्वा दाशरथिं प्रीत्या पूजयामास मौनिराट्। पप्रच्च कुशलं दृष्ट्वा जटाबल्कलधारिणम्। राज्यं प्रशासितस्त्यद्य किमेतत् बल्कलादिकम्। आगतोऽसि किमर्थं त्वं विपिनं मुनिसेवितम्। भरद्वाजः तु सर्वज्ञः। भरद्वाजतुल्या ये ऋषयः महर्षयः सन्ति ते तु सर्वज्ञाः, सर्वं ते जानन्ति। तथापि अत्र जिज्ञासां कृतवान् भरतमुद्दिश्य। ज्ञात्वा दाशरथिं, यदा स प्रणामादनन्तरं भरद्वाजः अवगतवान् यत् अयं प्रणामनिवेदकः न कोऽपि वा तु दाशरथि साक्षात्, दशरथनन्दनः भरतः साक्षात्। तदानीं प्रीत्या पूजयामास स मौनिराट्। दाशरथिं प्रीत्या पूजयामास मौनिराट्। मौनिराट् नाम मौनिषु राजा, मुनिश्रेष्ठः स भरद्वाज। भरद्वाज यद्यपि भरतः भरद्वाजं प्रति साष्टांग प्रणिपातं निवेदितवान्, स भरद्वाजोऽपि तस्मै पूजयामास। यतः सोऽपि जानाति यत् अयं विष्णु अंशसमुद्भूतः। एते चत्वार भ्रातरः विष्णुअंशसमुद्भूताः। एतत् सर्वे एव जानन्ति। स भरद्वाज एतत् अवगतवान् सम्यक्। अतएव यद्यपि भरद्वाज सविदे साष्टांग प्रणिपातं कृतवान् स भरतः, परन्तु स मौनिराट् भरद्वाजः प्रीत्या पूजयामास दाशरथिम्। पप्रच्च कुशलं दृष्ट्वा जटाबल्कलधारिणम्। यतः राजप्रमुखात् रामप्रमुखात् पूर्वमेव स भरद्वाजः अवगतवान् यत् मम वनवासार्थं यदा प्रस्थानम् अभूत् अयोध्यातः, तदनन्तरं तु भरत एव राजसिंहासनारूढः भविष्यति। एतत्तु रामचन्द्रप्रमुखात् स अवगतवान् भरद्वाजः। परन्तु इदानीं तस्य भरतस्य राजवेषम् अदृष्ट्वा बल्कलवेषं दृष्ट्वा तु किञ्चित् विस्मितः स अभूत् स भरद्वाजः। अतः स कथयति पप्रच्छ दृष्ट्वा जटाबल्कलधारिणं। जटाबल्कलधारिणं तं दृष्ट्वा नाम सोऽपि वनवासी। वनवासिनः एतदेव लक्षणम्।
जटाधारणं कुर्वन्ति केशविन्यासं ते कदापि न कुर्वन्ति तथा वस्त्रं कुत्र उपलभ्यते अत्र तु वनप्रदेशेषु यद्वस्त्रम् अस्माभिः परिधीयते तन्न उपलभ्यते अतएव वृक्षवल्कलम् एव ते परिदधति। भरतः तथैव कृतवान्। अतएव तादृशं जटावल्कलधारिणं भरतं दृष्ट्वा स तु राज्यं प्रशासतस्तेऽद्य किमेतद्वल्कलादिकम् एवं स भरद्वाज तं भरतमुद्दिश्य पृष्टवान् जिज्ञासितवान्। राज्यं प्रशासतः यतः त्वमसि राजा श्रीरामप्रमुखात् स अवगतवान् आसीत् यत् तस्य अवर्तमानदशायां रामचन्द्रस्य अवर्तमानदशायां स एव राजा भविष्यति इति। अतएव बहुनि एव दिनानि बहवः एव दिवसाः अतिक्रान्ताः। अतएव भरद्वाजः अवगतवान् आसीत् यत् इतः पूर्वं भरतः राजसिंहासनारूढः अभूत् इति। परन्तु इदानीं तस्य एतद् वल्कलादिकं दृष्ट्वा स कथयति कथं राज्यं प्रशासतः यतु राजा राज्यप्रशासनं करोति कथं स वल्कलधारी चीर्णधारी भवेत् कथं स जटामण्डलमस्तकः भवेत्। अतस्तस्य मनसि तु संशयः सञ्जातः मनसि जिज्ञासा सञ्जाता। आगतोऽसि किमर्थं त्वं विपिनं मुनिसेवितं। राजा तु प्रायः राज्यमध्ये एव विराजते क्वचित् क्वचित् तु मृगयार्थं ते वनगमनं कुर्वन्ति। परन्तु तदानीं यदा ते वनगमनं कुर्वन्ति मृगयार्थं पशुवधार्थं तदापि तु जटावल्कलपरिधानं ते न कुर्वन्ति। परन्तु इदानीम् एतद्दृश्यते यत् स समागतः जटावल्कलं धृत्वा एव तथा विपिनं समागतः। विपिनं तु मुनिसेवितं। विपिनं नाम अरण्यम्। अरण्ये तु मुनयः एव तिष्ठन्ति। ते तत्र ध्यानादिकम् अध्यात्मचर्चामेव कुर्वन्ति। तेषाम् अध्यात्मचर्चा प्रभावात् यतः ते तत्त्वदर्शिनः तेषां मनसि किमपि द्वेषः नास्ति कोऽपि द्वेषः नास्ति तेषां मनसि। अतएव विपिने तेषां किमपि भयमपि न विद्यते। हिंस्र पशुभ्यः तेषां किमपि भयं न विद्यते। अतः स्वच्छन्दं ते विपिनमध्ये तिष्ठन्ति। अतः स कथयति विपिनं तु मुनिसेवितं मुनिभिः सेवितं मुनिभिः तत्र स्थीयते तत्र मुनीनाम् अवस्थानं भवति विपिने। अतएव तत्र किमर्थं त्वम् आगतोऽसि। भरद्वाजवचः श्रुत्वा भरतसाश्रुलोचनः सर्वं जानासि भगवन् सर्वभूताशयस्थितः तथापि पृच्छसे किञ्चित् तदनुग्रह एव मे। यथा भरद्वाजः विस्मितः अभूत् जटावल्कलधारिणं भरतं दृष्ट्वा भरतोऽपि एतादृशीं जिज्ञासां श्रुत्वा किञ्चित् विस्मयान्वितः अभूत्। अतः स कथयति सर्वं जानासि भगवन् सर्वभूताशयस्थितः तथापि पृच्छसे किञ्चित् तद् अनुग्रह एव मे। त्वं नाम भवान् सर्वं जानासि हे भगवन्। अत्र तु सम्बोधनं भगवन् इति। भगवन् इत्युक्ते परमात्मा परमेश्वरः तथा ये तु महानुभावाः तत्त्वदर्शिनः तथा भरद्वाजवत् तत्त्वदर्शिनः तां प्रति भगवत् सम्बोधनमपि भवति। भगवान् भाष्यकारः भगवान् सूत्रकारः उत्पत्तिञ्च विनाशञ्च भूतानाम् आगतिं गतिं वेत्ति विद्याम् अविद्याञ्च स वाच्यो भगवान् इति कारिकायका विद्यते। परन्तु भगवान् इत्यस्य प्राथमिको अर्थः भगः एतत् ऐश्वर्यञ्च समग्रञ्च वीर्यश्च यशस्य ज्ञानवैराग्यं चैव
षण्णां भग इति रणा। भग यस्य विद्यते स एव भगवान् इति भगवत् शब्दस्य तु प्राथमिको अर्थः। भग अस्य अस्ति इति भगवान्। अतः भग इत्युक्ते तु एतत् यत् इदानीमेव मया समुदाहृतम् ऐश्वर्यस्य वीर्यस्य इत्यादिकं तत्र पूर्णतया यस्य विद्यते पूर्णतया स्वाभाविकतया यस्मिन् विद्यते स तु भगवान्। ऐश्वर्यस्य समग्रस्य वीर्यस्य यशस्य ज्ञानवैराग्यश्चैव षण्णां भग इति रणा। एतत् षट्कम् एव भग शब्दवाच्यम्। ऐश्वर्यं वीर्यं यशः श्रीः ज्ञानं वैराग्यं परन्तु समग्रस्य एतेषां सर्वेषां अस्तित्वं भगवती एव विराजते स्वाभाविकतया। ये योग साधनं कुर्वन्ति एतादृशी योग शक्तिस्तेषां क्वचित् भवति। वीर्यं महाशक्ति तेषु क्वचित् क्वचित् तु समुद्भवति। महाशक्तिः प्रादुर्भावो भवति। अणिमा लघिमा गरिमा इत्यादिकं तेषु संस्फुरति। परन्तु योगशक्त्या एव एतत् संस्फुरणं। योगशक्तिवशादेव योगशक्तिबलरूपेण योगशक्ति तैरधिकृता तत्फलतया तत्परिणामतया तेषु महापुरुषेषु एतासां शक्तीनां प्रादुर्भावो भवति। एतेन किं संसूचितं यत् एताः शक्तयः न स्वाभाविक्यः एव तेषु विद्यन्ते। परन्तु भगवती तु स्वाभाविकतया ऐश्वर्यं वीर्यं परन्तु समग्रम् ऐश्वर्यं समग्रं वीर्यं समग्रं ज्ञानं समग्रं यशः समग्रं वैराग्यम् एवं सर्वं यत् अत्र कारिकायाम् उक्तं सर्वं तु पूर्णतया स्वाभाविकतया भगवती विद्यते। अतएव भगशब्दस्य एतत् षट्कम् इत्यर्थः। भगवान् तु स एव यत्र एतत् षट्कं सर्वदैव विद्यते। परन्तु अत्र भरद्वाजम् उद्दिश्य भगवन् इति सम्बोधनं कृतं भरतेन। एतेन किं सूचितं? भूतानाम् आगतिं गतिं वेत्ति विद्याम् अविद्याञ्च स वाच्यो भगवान् इति। अत्र भगवत् शब्दस्य तु न परमात्म रूपेण व्यवहारः, परन्तु यः तपस्यादिना साधनाभ्यासेन यः पूर्णताम् अधिगतवान् तमुद्दिश्य एव भगवत् शब्दस्य प्रयोगो भवति। वेत्ति विद्याम् अविद्याञ्च स वाच्यो भगवान् इति। उत्पत्तिञ्च विनाशञ्च भूतानाम् आगतिं गतिम्। उत्पत्तिं कथम् उत्पत्तिर्भवति, कथं भूतानां विनाशो भवति, अविद्या का विद्यापि का, एतत् सकलं यो जानाति। कथं जानाति? ग्रन्थपाठतः इति तु न, परन्तु तत्त्वसाक्षात्कारद्वारा एतत् सकलं तस्य हृदि स्फुरति। स्वतत्त्वदर्शी एव भगवत् शब्दवाच्यः। अत्र भरद्वाजम् उद्दिश्य अपि स भरतः कथयति भगवन् सर्वं जानासि सर्वभूताशयस्थितः स तु सर्वज्ञो भवति। यस्सर्वज्ञः सर्ववित् इति मुण्डकोपनिषदि समम्नातं। यस्सर्वज्ञः सता सर्ववित् एतत्तु परमात्म विषये समम्नातं। सर्वं जानाति विशेषरूपेण स
सर्वं जानाति समग्रतया अतएव स सर्वज्ञ सर्वविद् प्रत्येकं वस्तुनः ज्ञानं तस्य अस्ति प्रत्येकं जनस्य ज्ञानं तस्य अस्ति पुनरपि सामग्रिकतया एते मनुष्याः मनुष्यत्वविशिष्टाः एतद् ज्ञानं तस्य अस्ति अतएव सामान्यतया विशेषतया स सर्वं जानाति अतएव सर्वज्ञ सर्ववित् इति भगवद्विषये समाम्नातं तत्र मुण्डकोपनिषदि। परन्तु यः तत्त्वदर्शी सोऽपि कथञ्चित् एवं जानाति स सर्वज्ञो भवति। अतएव अत्र उच्यते यत् सर्वभूताशयस्थितः भरद्वाजमुद्दिश्य स कथयति भवान् सर्वभूताशयस्थितः सर्वभूतानाम् आशयः इत्युक्ते हृदयं तत्र तिष्ठति इति स्थितः सर्वभूताशय सर्वप्राणीनां हृदयनिवासी भरद्वाज। एतेन किं सूचितम् एतदेव सूचितं यत् स परमात्मना सह ऐक्यम् अनुभूतवान् तत्र तस्मिन् माया संस्पर्श कथमपि नास्ति यत्पूर्वं निर्दुमः वह्निज्वलन्तमिव पावकम् इत्यनेन संसूचितम् एतेन एतदेव संसूचितं यत् स ईश्वरवत् परमेश्वरवत् सर्वमेव जानाति यथा परमेश्वरः सर्वहृदयनिवासी एवं भरद्वाजोऽपि सर्वेषां हृदयनिवासी। अतः कथयति यतः भवान् सर्वेषां हृदयनिवासी इत्युक्ते ममापि हृदयनिवासी अतएव मम आगमनं प्रति कारणं जटामण्डलधारणं प्रति जटाबल्कलधारणं प्रति किं कारणं तत्सर्वं भवान् जानाति अतएव किमर्थं पुनरपि पृच्छसि। एतदेव अत्र भरतेन जिज्ञासितं सर्वं जानासि भगवान् सर्वभूताशयस्थितः तथापि पृच्छसे किंचित् तद अनुग्रह एव मे। पुनरपि अपाणिनीय प्रयोगः पृच्छसे इति तो प्रायः न भवति पृच्छसि पृच्छसे अत्र तो आत्मनेपदे कथमपि भवति तो तथापि पृच्छसे किंचित् तद अनुग्रह यतः भवान् कृपया एव एतद् जिज्ञासितवान् मम मुखतः किंचित् ज्ञातुम् एव एतादृशं प्रश्नं भवान् पृष्टवान्। मम तु अवकाशः अभूत् भवद्भिः सह आलापं कर्तुम्। अयमवकाशः तु भवतः मां प्रति आनुकूल्यम् एव। ये महामानवाः महापुरुषाः तत्त्वदर्शिनः ते तु सामान्यमनुष्यैः सह प्रायेण आलापादिकं न कुर्वन्ति यतः एते सामान्यमनुष्याः एतैः सह आलापेन किम् एवं तु ते चिन्तयन्ति। परन्तु भरद्वाजः अत्र सर्वं विज्ञायापि भरतं प्रति एतादृशं प्रश्नं कृतवान् यथा भरतः तं प्रति किञ्चित् वदेत् इति चिन्तयित्वा एव स भरद्वाजः भरतं प्रति एवम् उक्तवान्। एतत् अवगतवान् सद्य एव तत्क्षणम् एव स भरतः अतः कथयति अयम् अनुग्रहः तद् अनुग्रह एव मे मम प्रति भवतः अयम् इयम् अनुकम्पा। कैकेय्या यत् कृतं कर्म रामराज्य विघातनं वनवासादिकं वापि न जानामि किंचन भवत्पादयुगं मेद्य प्रमाणं मुनिसत्तम इत्युक्त्वा पादयुगलं मुनिः स्पृष्ट्वा आर्तमानसः ज्ञातुमर्हसि मां देव शुद्धो वा अशुद्ध एव वा। एवं सर्वं वर्णयति स भरतः। इदानीं कालः तु अतिक्रान्तः अस्माकम् आलोचनम् अत्रैव विरामं जातु। भगवान् श्रीरामचन्द्रः सर्वेषां कल्याणं विदधातु। ॐ रामाय रामचन्द्राय रामभद्राय वेदसे रघुनाथाय नाथाय
सीतायाः पतये नमः।